या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितां नमः तस्यै नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थितां नमः तस्यै नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थितां नमः तस्यै नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थितां नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मातुरूपेण संस्थितां नमः तस्यै नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थितां नमः तस्यै नमो नमः।